संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने यावत और तावत शब्दों का प्रयोग करना सीखा। इस पाठ के आरंभ में हम उनका अभ्यास करेंगे और बाद में दूसरे प्रश्नवाचक शब्दों का अध्ययन करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवताम सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं यावत् तावत् इत्यनयोः सम्यक् अभ्यासं कृतवन्तः। इदानीं किञ्चित् पुनस्मरणं कुर्मः। यथा रामः यावत् धनम् इच्छति तावत् सोमः ददाति। यावत् शिष्यः प्रश्नं पृच्छति तावत् शिक्षकः उत्तरं ददाति। यावत् अहम् अन्नं खादामि तावत् सः न खादति। यावत् भीमस्य शौर्यमस्ति तावत् बकासुरस्य नास्ति। यावत् जलं समुद्रे अस्ति तावत् जलं कूपे नास्ति। यावत् रामायणं बृहत् अस्ति तावत् रघुवंशं नास्ति। यावत् सः सुन्दरतया लिखति तावत् एषा न लिखति। एतादृशवाक्यानि वदन्ति वा? यावत् ज्ञानं मया प्राप्तव्यं तावत् न प्राप्तवती। यावत् मनुष्यस्य समीपे धनं भवति तावत् भाण्डवाः भवन्ति। यावत् बुभुक्षा भवति तावत् खादामि। सूर्यः यावत् प्रकाशते चन्द्रः तावत् न प्रकाशते। आञ्जनेयस्य यावत् सामर्थ्यमस्ति तावत् सामर्थ्यम् अन्यस्य नास्ति। यावत् वृक्षाः भवन्ति तावत् वृष्टिः भवति। यावत् वृक्षाः भवन्ति तावत् वृष्टिः भवति। रामः यावत् पठति तावत् स्मरति। जनाः यावत् पुण्यं कुर्वन्ति तावत् फलं प्राप्नुवन्ति। उत्तमम्। अहं यावत् संस्कृतं वदामि तावत् अन्यभाषां न वदामि। वयं यावत् पठामः तावत् स्मरामः। कृषकः यावत् कार्यं करोति तावत् फलं न प्राप्नोति। कृषकः यावत् कार्यं करोति तावत् फलं न प्राप्नोति। यावत् पिपासा न भवति तावत् अहं जलं न पिबामि। स्यूते यावत् धनम् अस्ति तावत् अहं ददामि। यावत् मम मनः अस्ति तावत् पठामि। तस्याः सौन्दर्यं यावत् अस्ति तावत् एतस्याः नास्ति। तस्याः सौन्दर्यं यावत् अस्ति तावत् एतस्याः नास्ति। मन्त्री यावत् वदति तावत् न कार्यं करोति। कृशः यावत् सम्यक् भोजनं न करोति तावत् स्थूलः न भवति। सः यावत् पुस्तकं पठति तावत् ज्ञानं वर्धते। यावत् संस्कृतं पठामि तावत् वक्तुं न शक्नोमि। पुनः वदतु। यावत् संस्कृतं पठामि तावत् संस्कृतं वक्तुं न शक्नोमि। इदानीं सर्वक्रियापदानि उपयुज्य यावत् तावत् इति संयोज्य वाक्यानि वदामः। यथा अहं यावत् जानामि तावत् न वदामि। अहं यावत् पठामि तावत् न स्मरामि। मम समीपे यावत् धनम् अस्ति तावत् न ददामि। इदानीं भवन्तः ईदृशवाक्यानि वदन्ति वा? अहं यावत् खादामि भवान् तावत् भवान् ददाति वा? अहं यावत् खादामि भवान् तावत् ददाति वा? ददामि। यावत् सा नृत्यति तावत् गायति। भवान् यावत् पाठयति तावत् अहं शृणोमि। माता यावत् परिवेशयति तावत् अहं खादामि। पिता यावत् ददाति तावत् अहं स्वीकरोमि। पिता यावत् ददाति तावत् अहं स्वीकरोमि। उत्तमम्। यावत् सा वदति अहं
तावत् न वदामि। यावत् सः पठति तावत् अहं लिखामि। यावत् दुःखम् अनुभवामि तावत् सुखं प्राप्नोमि। यावत् दुःखम् अनुभवामि तावत् सुखं प्राप्नोमि। सः यावत् क्रीडति तावत् न पठति। सः यावत् पृच्छति तावत् वदामि। यावत् अहं पिबामि तावत् न खादामि। यावत् परिश्रमं करोमि तावत् सम्पादयामि। अहं यावत् जानामि तावत् लिखामि। सः यावत् वदति तावत् न करोति। यावत् पश्यामि तावत् न दृश्यते। सः यावत् गायति तावत् अहं शृणोमि। यावत् अध्ययामि तावत् दधामि। यावत् अध्ययामि तावत् ददामि। अहं यावत् जानामि तावत् वदामि। इदानीम् अन्यमेकं नूतनम् अंशं जानीमः। कति स्वार्थफलानि सन्ति? त्रीणि स्वार्थफलानि सन्ति। उत्तमम्। कति कदलीफलानि सन्ति? एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश। कति कदलीफलानि सन्ति? त्रयोदश कदलीफलानि सन्ति। कति पुरुषाः सन्ति? एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव नव पुरुषाः सन्ति। उत्तमम्। कति बालिकाः सन्ति? एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश दश बालिकाः सन्ति। आहत्य कति विद्यार्थिनः सन्ति? आहत्य नवदश विद्यार्थिनः सन्ति। इदानीं कति इति प्रश्नार्थकशब्दम् उपयुज्य प्रश्नकरणं ज्ञातवन्तः। कति जन प्रश्नान् पृच्छन्ति वा? भवतां कोशे कति रूप्यकाणि सन्ति? मम कोशे द्विशतरूप्यकाणि सन्ति। तत्र कति फलानि सन्ति? तत्र षोडश फलानि सन्ति। भवतः कति भार्याः सन्ति? मम एका एव भार्या अस्ति। भवतः कति पुत्राः सन्ति? मम एकः पुत्रः अस्ति। तत्र कति सुधाखण्डाः सन्ति? तत्र षट् सुधाखण्डाः सन्ति। तत्र कति पुस्तकानि सन्ति? तत्र सामान्यतः विंशति पुस्तकानि सन्ति। तत्र कति कदलीफलानि सन्ति? त्रयोदश कदलीफलानि सन्ति। भवतः कति दन्तानि सन्ति? मम द्वयं वैद्यः निष्कासितवान्, त्रिंशत् दन्ताः सन्ति। उद्यानवने कति वृक्षाः सन्ति? कस्मिन् उद्यानवने? लालबाग् उद्यानवने। लालबाग् उद्यानवने एकसहस्र पञ्चशत पञ्चषष्टि वृक्षाः सन्ति। तत्र कति स्वादफलानि सन्ति? अत्र त्रीणि स्वादफलानि सन्ति। भवतः वदने कति श्मश्रूणि सन्ति? श्मश्रुगणा गणयन्ति। प्रकोष्ठे कति घटाः सन्ति? प्रकोष्ठे द्वादश घटाः सन्ति। सप्ताहे कति दिनानि भवन्ति? सप्ताहे सप्तदिनानि भवन्ति। आकाशे कति नक्षत्राणि भवन्ति? अगणितानि नक्षत्राणि सन्ति आकाशे। भगवद्गीतायां कति श्लोकाः सन्ति? भगवद्गीतायां सामान्यतः सप्तशतं श्लोकाः सन्ति। ब्रह्मणः कति नेत्राणि सन्ति? ब्रह्मणः अष्टनेत्राणि सन्ति। प्रकोष्ठे कति आसन्दाः सन्ति? प्रकोष्ठे सामान्यतः द्वाविंशतिः आसन्दाः सन्ति। प्रकोष्ठे कति जनाः सन्ति? प्रकोष्ठे द्वाविंशतिः जनाः सन्ति। भवतः समीपे कति लेखन्यः सन्ति? मम समीपे पञ्च लेखन्यः सन्ति। इदानीं वयं कति इति प्रश्नार्थकशब्दं सम्यक् ज्ञातवन्तः। इदानीं नूतनमेकं प्रश्नार्थकशब्दं जानीमः। कूप्यां किञ्चित् जलम् अस्ति। इदानीं प्रश्नकरणं कथम्? कूप्यां किञ्चित् जलम् अस्ति। कूप्यां कियत् जलम् अस्ति? कूप्यां कियत् जलम् अस्ति?
प्रश्नकरणं कथम् गुह्यां कियत् जलम् अस्ति उत्तमं पुनः पृच्छन्तु गुह्यां कियत् जलम् अस्ति कूप्यां किञ्चित् जलम् अस्ति चषके पूर्णं जलम् अस्ति चषके पूर्णं जलम् अस्ति चषके कियत् जलम् अस्ति चषके कियत् जलम् अस्ति पुनः पृच्छन्तु चषके कियत् जलम् अस्ति उत्तमम् पात्रे किञ्चित् लवणम् अस्ति पात्रे किञ्चित् लवणम् अस्ति पात्रे कियत् लवणम् अस्ति पात्रे कियत् लवणम् अस्ति पुनः पृच्छन्तु पात्रे कियत् लवणम् अस्ति पात्रे किञ्चित् लवणम् अस्ति कूप्याम् अर्धं तैलम् अस्ति कूप्याम् अर्धं तैलम् अस्ति कूप्याम् कियत् तैलम् अस्ति पृच्छन्तु कूप्याम् कियत् तैलम् अस्ति उत्तमं पुनः अहं प्रदर्शयामि भवन्तः प्रश्नं कुर्वन्तु कूप्यां किञ्चित् जलम् अस्ति कूप्यां कियत् जलम् अस्ति उत्तमम् चषके पूर्णं जलम् अस्ति चषके कियत् जलम् अस्ति उत्तमम् पात्रे किञ्चित् लवणम् अस्ति पात्रे कियत् लवणम् अस्ति उत्तमम् कूप्याम् अर्धं तैलम् अस्ति कूप्याम् कियत् तैलम् अस्ति वयं कति इति शब्दं कियत् इति शब्दं च ज्ञातवन्तः इदानीम् एकवारं वदन्तु कति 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 कियत् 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 यदा संख्यात्मकं उत्तरं अपेक्षितं भवति तदा कति इति प्रश्नार्थकशब्दः यदा परिमाणात्मकं उत्तरं अपेक्षितं भवति तदा कियत् इति प्रश्नः उदाहरणार्थं कूप्याम् अर्धं तैलम् अस्ति कूप्यां कियत् तैलम् अस्ति हस्ते पञ्च अङ्गुल्यः सन्ति हस्ते कति अङ्गुल्यः सन्ति एवं कति इति अत्र उत्तरं किमस्ति पञ्च इति सङ्ख्यात्मकम् उत्तरमस्ति अतः कति इति प्रश्नार्थकशब्दस्य उपयोगः समुद्रे बहु जलमस्ति समुद्रे कियत् जलमस्ति एवम् अत्र बहु इति परिमाणात्मकम् अतः कियत् जलम् अस्ति ज्ञातं वा इदानीं वयं कति कियत् इत्यनयोः उपयोगं ज्ञातवन्तः अहं कतिचन शब्दान् वदामि अनयोः योग्यं शब्दं योजयित्वा पुनः वदन्तु उदाहरणार्थम् उष्णं कियत् उष्णं प्रकोष्ठाः कति प्रकोष्ठाः ज्ञातं वा ज्ञातं वदन्तु उष्णं कियत् उष्णं शैत्यं कियत् शैत्यं दीर्घं कियत् दीर्घं प्रकोष्ठाः कति प्रकोष्ठाः मार्गाः कति मार्गाः शैत्यं कियत् शैत्यं औन्नत्यं कियत् औन्नत्यं कष्टं कियत् कष्टं जनाः कति जनाः विद्यार्थिनः कति विद्यार्थिनः सुखं कियत् सुखं दुःखं कियत् दुःखं इदानीम् अन्यमेकम् अभ्यासं कुर्मः अहम् उत्तरं वदामि भवन्तः प्रश्नं कुर्वन्तु तस्य गृहे दशजनाः सन्ति तस्य गृहे कति जनाः सन्ति रमेशस्य समीपे विंशतिः रूप्यकाणि सन्ति रमेशस्य समीपे कति रूप्यकाणि सन्ति राघवस्य बहु धैर्यम् अस्ति राघवस्य कियत् धैर्यम् अस्ति रमेशस्य समीपे कति रूप्यकाणि सन्ति सः कष्टं सहते सः कियत् कष्टं सहते
गोविन्दः दशवाक्यानि उक्तवान् पानीयं बहु उष्णमस्ति जीवने अल्पं सुखम् अनुभूतम् रावणस्य दश मुखानि सन्ति कति कियत् ये दोनों भी प्रश्नवाचक शब्द हैं प्रश्न करने में ही इनका उपयोग होता है जहां उत्तर संख्या रूप में हो वहां कति शब्द का प्रयोग करना चाहिए जैसे कति कदली फलानि सन्ति कई वाक्यों में उत्तर परिमाण वाचक होता है वहां प्रश्न करने में कियत शब्द का प्रयोग करना चाहिए जैसे कूप्याम कियत तैलम अस्ति जैसे कि आप जान गए होंगे इन दोनों के प्रयोग में थोड़ी सी सावधानी रखनी चाहिए पूर्वतन पाठे अस्माकम् इति शब्दस्य उपयोगं ज्ञातवन्तः किञ्चित् पुनस्मरणं कुर्मः अस्माकं देशः सुन्दरः अस्ति अस्माकं देशं देवताः अपि इच्छन्ति अस्माकं आदिकविः वाल्मीकिः अस्माकं नगरं बहु सुन्दरम् अस्ति अस्माकं विश्वं अद्भुतम् अस्ति एवं कतिचन वाक्यानि वदन्ति वा अस्माकं देशे बहवः भाषाः सन्ति उत्तमम् अस्माकं गृहं दूरम् अस्ति अस्माकं राज्यः भारते अस्ति अस्माकं राज्यं भारते अस्ति उत्तमम् अस्माकं गृहं शुनकः अस्ति अस्माकं गृहे पुनः वदतु अस्माकं गृहे शुनकः अस्ति अस्माकं विद्यालये प्रयोगालयः अस्ति उत्तमम् अस्माकं गृहे ग्रन्थालयः अस्ति अस्माकं राष्ट्रभाषा हिन्दी अस्माकं गृहे नारिकेलवृक्षः अस्ति अस्माकं गृहे कूपः अस्ति अस्माकं देशे बह्व्यः नद्यः प्रवहन्ति अस्माकं गृहे यानानि सन्ति अस्माकं गृहे दूरदर्शनं नास्ति अस्माकं विश्वविद्यालयः सम्यक् अस्ति उत्तमम् अस्माकं गृहस्य परितः परिसरः सुन्दरः अस्ति अस्माकं गृहं परितः परिसरः सुन्दरम् अस्ति अस्माकं संस्कृतेन मूलं संस्कृतम् उत्तमम् अस्माकं देशे बहु बलिष्ठयुतसैन्यम् अस्ति अस्माकं देशः भारतदेशः अस्माकं देशे गङ्गानदी प्रवहति उत्तमम् वयम् इदानीम् एकं सुभाषितं शृणुमः गुणदोषौ बुधो गृह्णन् इन्दुक्ष्वेड विवेश्वरः शिरसाश्लाघते पूर्वं परं कण्ठे नियच्छति गुणदोषौ बुधो गृह्णन् इन्दुक्ष्वेडा विवेश्वरः शिरसाश्लाघते पूर्वं परं कण्ठे नियच्छति शिरसाश्लाघते पूर्वं परं कण्ठे नियच्छति परं कण्ठे नियच्छति एतस्मिन् सुभाषिते सज्जनाः कथं व्यवहारं कुर्वन्ति इति विषयः अस्ति सज्जनाः समाजे गुणान् दोषान् पश्यन्ति तदा कथं व्यवहारं कुर्वन्ति एवमेव शिवः चन्द्रविषयोः कुत्र किमर्थं स्थानं दत्तवान् एवमेव अस्माभिः जीवने कथं वर्तितव्यम् इति एते अंशाः सुभाषिते वर्णिताः सन्ति सुन्दरतया चन्द्रः श्वेतः सुन्दरः शीतलः आकर्षकः अतः शिवः चन्द्रं
मस्तके स्थापयित्वा लोकेभ्यः प्रदर्शयति। स एव शिवः प्राणापहारकं परपीडकं हालाहलं विषं कंठे निगूहितवान्। सज्जनाः अपि लोके सद्गुणान् पश्यन्ति दोषान् अपि पश्यन्ति, परंतु सर्वत्र दुर्गुणानां प्रकटनं नैव कुर्वन्ति। ते सर्वदा सर्वत्र सद्गुणानामेव प्रकटनं कुर्वन्ति, दोषान् सर्वान् तेपि कंठे एव निगूहितवन्तः। एवं सर्वत्र सद्गुणानेव प्रसारयन्तः उत्तमं परिसरं निर्मान्ति। वयमपि सदा अन्येषां सद्गुणान् प्रकटयामः, दोषान् कदापि नैव प्रकटयामः। एतेन समाजे उत्तमं परिसरं निर्मितं भवति। इस सुभाषित में सज्जनों के व्यवहार का वर्णन है। भगवान शंकर चंद्रमा को अपने शीश पर रखकर सारी दुनिया को दिखाते हैं, लेकिन वो विष को अपने गले में ही दबाकर रखते हैं, उसका प्रदर्शन नहीं करते। उसी तरह सज्जन पुरुष जब दूसरों के गुण देखते हैं तो उसके बारे में सबको बताते हैं, लेकिन वो दूसरों के दोषों के बारे में किसी से कुछ नहीं कहते। कश्चन महाराज आसीत्, सः धर्मबुद्धिः सुशीलः च आसीत्। तस्य दानकार्ये महती आसक्तिः। तस्य गृहं कोऽपि साहाय्यार्थं गच्छति चेत् कोऽपि रिक्तहस्तः न प्रतिगच्छति। तस्य गृहस्य प्रासादे सर्वत्र भोजनार्थं व्यवस्था आसीत्। ये केऽपि आगच्छन्तु तेषां भोजनव्यवस्था सुसमीचीनतया प्रचलति स्म। सहस्रशः जनाः भोजनं कुर्वन्ति स्म, सन्तोषेण गच्छन्ति स्म। ये ये गतवन्तः ते सर्वेऽपि महाराजस्य सद्गुणानां प्रशंसं कृतवन्तः। ते सर्वेऽपि अन्यत्र गत्वा महाराजस्य प्रशंसां कृतवन्तः। महाराजः महादाता अस्ति इति सर्वत्र वर्णनं कृतवन्तः। महाराजः अपि तत्सर्वं श्रुतवान्, तस्यापि महान् सन्तोषः जातः। यथा यथा सः जनानां वाक्यं श्रुतवान्, श्लाघनं श्रुतवान्, तस्य अहङ्कारः क्रमशः अधिकः जातः। एकविध विकृतिः समुत्पन्ना। सः चिन्तयति, मम नाम सर्वे वदन्ति वा न वा, किञ्चित् परीक्षां करोमि, विचारयामि इति एकस्मिन् दिने निश्चितवान्। भोजनम् एकस्मिन् दिने सर्वेषां समाप्तं, सर्वेपि उत्तिष्ठन्ति। महाराजः समीपे स्थित्वा सर्वान् विचारयति, भोजनं कथमासीत्, तृप्तिकररीत्या भोजनं स्वीकृतवन्तः वा इत्यादि विचारयति। तेऽपि सन्तोषेण महाराजस्य श्लाघनं कुर्वन्ति। एतां भोजनव्यवस्थां कः कृतवान् इति भवन्तः जानन्ति वा? प्रजाः वदन्ति, ओहो एतां व्यवस्थां महाराज एव कृतवान् इति वयं जानीमः, भवानेव कृतवान्, भवत्सदृशः दाता प्रपञ्चे एव नास्ति। पुनः महाराजः पृच्छति, भवन्तः मां स्मरन्ति वा? तदा जनाः वदन्ति, केवलम् अस्मिन् जन्मनि न, जन्मान्तरे अपि वयं भवतः नाम स्मरामः। तेन महाराजः अत्यन्तं सन्तुष्टः भवति। अन्ते एकः सन्यासी उत्तिष्ठति भोजनं कृत्वा। महाराजः तमपि पृच्छति, भोः महोदय, भवान् भोजनं सम्यक् स्वीकृतवान् वा? भवान् अन्यत्र कुत्रापि एतादृशदातारं दृष्टवान् वा? सः सन्यासी चिन्तयति, एतस्य अहङ्कारस्य किमपि औषधं करणीयम्। सः चिन्तयित्वा वदति, महाराज, भवतः भोजनव्यवस्थया अहम् अत्यन्तं सन्तुष्टः, भवान् उत्तममहादाता अस्ति, परन्तु भवतः अपेक्षया अत्यन्तश्रेष्ठदाता अन्यः अस्ति, अहं तम् आरम्भे सर्वदा स्मरामि, अनन्तरं भवन्तं स्मरामि। तदा महाराजस्य आश्चर्यं भवति, अरे मम अपेक्षया अन्यः श्रेष्ठः दाता कः अस्ति? कुतूहलेन पृच्छति सन्यासिनः समीपे, भोः कः अस्ति तादृशः महादाता, कृपया नाम वदतु। तदा सन्यासी वदति, पश्यतु महाराज, अस्माकं शरीरमस्ति, प्राणाः सन्ति, प्राणवायुः अस्ति, वाक्शक्तिः अस्ति, बुद्धिशक्तिः अस्ति, प्रपञ्चे सस्यानि, वृक्षाः, फलानि, धान्यं सर्वमपि अस्ति। एतत् सर्वं महादेवः
अस्माकं कृते दत्तवान् अस्ति। एतत् महत् दानं। भवानपि महान् पुरुषः एव, परन्तु भगवतः पुरतः भवान् अत्यन्तम् अल्पः एव भवति। परन्तु भगवान् एतत् सर्वं दत्तवान्, तस्य स्मरणम् अहं सर्वदा आदौ करोमि, अनन्तरं भवतः नाम स्मरामि। तदा महाराजः चिन्तयति, सत्यम्, एतत् सर्वं भगवता दत्तम्, अहं किं निर्मितवान्? भगवता दत्तमेव जनेभ्यः ददामि, तत्र महत् शौर्यं किम् अस्ति? तदा तस्य अहङ्कारः न्यूनः भवति, क्रमशः अहङ्कारः नष्टः भवति, सः अत्यन्तं कर्तव्यबुद्ध्या अनन्तरं दानधर्मादिकं करोति, भोजनस्य व्यवस्थां करोति, एतेन इतोपि तस्य कीर्तिः प्रपञ्चे प्रसारिता भवति। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः, नमो नमः। इसी के साथ ये पाठ अब समाप्त होता है। अगले पाठ में हम फिर मिलेंगे, तब तक के लिए धन्यवाद।